सच्चिदानंदम अवामरस गोचरम आत्मानमखिलाधारम आश्रये भीष्ट सिद्धये। वेदांत सार ग्रंथस्य विद्वन मनोरंजनी टीकायाः अध्ययने वयं प्रवृत्ता स्मः। तत्र पूर्वस्यां कक्षायां अयं विषयः अस्माभिर्ज्ञातः। ब्रह्मजिज्ञासायां धर्मानुष्ठान आनन्तर्यं न हेतुः, न धर्मजिज्ञासा हेतुः, न वा धर्मानुष्ठानम्, अयं विषयः पूर्वमुक्तः। तत्र धर्मानुष्ठानं यदि न हेतुः तर्हि अवश्यं गार्हस्थ्यधर्ममनुष्ठाय ततः परं सन्यासी भवेत् इत्यस्मिन् अर्थे यावन्ति वचनानि सन्ति तेषां का गतिः इति प्रश्ने सति तानि वचनानि अविरक्तविषयाणि, अर्थात् अविरक्तः ब्रह्मचारी भूत्वा गृही भवेत्, गृही भूत्वा वली भवेत् इत्येवं श्रुत्युक्तक्रमानुसारम् आश्रमादाश्रमं गच्छेत्। विरक्तस्तु यः यस्मिन् कस्मिन् अपि आश्रमे सः भवितुमर्हति सः साक्षादेव परिव्राट् भूत्वा गच्छेत्। एवञ्च वैराग्यमेव सन्न्यासहेतुः, विरक्तः सन्न्यासी भूत्वा वेदान्तविचारः कुर्यात् इत्यर्थः अस्माभिर्ज्ञातः। अनन्तरम् अग्रे एवं पङ्क्तिः भवति, एतेन यज्ञादिधि यजमानः जरयावास्मान् मुच्चेरन् वीरः वा एष देवानां योग्निमुद्वासयति इत्यादि श्रुतयः ऐकाश्रम्यत्वाचार्याः प्रत्यक्षविधानात् गार्हस्थ्यस्य इत्यादि स्मृतयश्च व्याख्याता व्यजितव्या। तत्र एवम् आक्षेपः भवितुमर्हति, अन्यद्वचनं स्वीकृत्य एवम् एकं वचनमस्ति, यज्ञादिधि यजमानस्वर्गल्लोकमेति इति श्रुतिः। अस्यमर्थः यज्ञः नाम यज्ञजन्यम् अपूर्वं, यज्ञायुधि नाम यज्ञजन्यम् अपूर्वमेव स्वर्गलोकं प्रस्थितस्य यजमानस्य साधनम्। अतः मरणपर्यन्तमपि कर्म अनुष्ठाय मरणानन्तरं यज्ञजन्यम् अपूर्वं स्वीकृत्य सः परलोकं गच्छति इति श्रुत्यर्थः। एतेन इदमवगम्यते मरणपर्यन्तमपि यज्ञादिकं कर्म कर्तव्यम् इत्येकः आक्षेपः। अनन्तरम् अपरं वचनं भवति, जरया वा अस्मानमुच्चेरन्, तत्र एवमस्ति वचनम्, एतद्वै जरामर्यम् अग्निहोत्रम्, एतद्वै जरामर्यं सत्रं यदग्निहोत्रं, जरया वा ह्येवास्मानमुच्चेरन् मृत्युना वा। अस्य अयमर्थः, अग्निहोत्रं नाम जरामर्यं सत्रं, जरापर्यन्तं मरणपर्यन्तं वा एतदनुष्ठेयम्। अत्यन्तं जराग्रस्तः वर्तते, किमपि कर्तुम् अशक्तः, तदा कर्म त्यक्तुं शक्नोति, अथवा मृतः कर्म त्यक्तुं शक्नोति, अन्यथा तु अवश्यं सर्वैः कर्म कर्तव्यम्। अतः एतत् सत्रं तु जरामर्यं जरामरणपर्यन्तं कर्तव्यम् इति एकं वचनं। ततः परं वीरः वा एष देवानां यः अग्निम् उद्वासयति, अग्नेः उद्वासनं विसर्जनं केनापि कर्तुं न शक्यते। अग्नेः विसर्जनं नाम अग्निसाध्यं कर्म, तस्य त्यागः, तस्य कर्मणः त्यागः केनापि न कर्तव्यः, सः वीरहत्यासमः इति अन्या श्रुतिः निन्दति इत्यादि श्रुतयः। एतैः श्रुतिवाक्यैः इदं ज्ञायते सर्वैः विरक्तैर्वा अविरक्तैर्वा सर्वैरपि कर्म कर्तव्यम्। अनन्तरं पुनः पूर्वपक्षी स्मृतिवचनम् उदाहरति, ऐकाश्रम्यन् त्वाचार्याः प्रत्यक्षविधानात् गार्हस्थ्यस्य, धर्मसूत्रकारः वदन्ति मुख्यः आश्रमः कः भवति, गृहस्थाश्रमः, गृहस्थाश्रममाश्रित्येव अन्ये सर्वे वर्तन्ते। अतः एवं प्रशंसा क्रियते, गृहस्थाश्रम एव आश्रमः, अन्ये तु आश्रमापि न भवन्ति इति तस्य प्रशंसा क्रियते, तेन सन्न्यासस्यापि निराकरणं कृतं भवति इति आक्षेपः। एवञ्च श्रुतिस्मृतिबलात् आक्षेपे कृते सति तेषामपि व्याख्यानं कृतं भवति इति वदति ग्रन्थकारः। कुतः, यथा कर्मत्यागः न कर्तव्यः इत्यस्मिन्नर्थे वचनानि भवन्ति, एवमेव कर्मत्यागः कर्तुं शक्यः अधिकारिणा सता पुरुषेण इत्यस्मिन्नपि अर्थे वचनानि सन्ति। तानि कानि वचनानि इत्युक्तौ एकैकम् उदाहरति, ब्रह्मचर्यादेव प्रव्रजेत्,
ब्रह्मचर्यादेव प्रव्रजेत प्रव्रज्यां स्वीकर्तुं शक्नोति परिव्राट् भवितुम् अर्हति। यः विरक्तः अच्छा वैराग्यमेव हेतुः सः ब्रह्मचारी वा भवेत् गृहस्थो वा, अतः ब्रह्मचर्यादेव प्रव्रजेत। अनन्तरं यदहरेव विरजेत् तदहरेव प्रव्रजेत्। प्रव्रज्या कदा स्वीकर्तव्या? गृहस्थाश्रमानन्तरं वानप्रस्थाश्रमानन्तरम् इति न, यदहरेव विरजेत् यस्मिन् दिने वैराग्यम् आगतं तस्मिन्नेव दिने सः परिव्राट् भवितुमर्हति। अनन्तरम् अथ पुनः औरती वा व्रती वा इति अपरं वचनं, तत्र जाबारुपनिषदि अथ पुनः औरती वा व्रती वा स्नातको वा अस्नातको वा उत्सन्नाग्निः अनग्निको वा इत्येवं रीत्या एकं वचनं वर्तते। तस्य अयमर्थः यदि सः विरक्तः अस्ति, सः यः कोऽपि भवितुमर्हति, तस्य अवश्यं तेन व्रतम् औरति गोदोहनादि व्रतम्। एवं स्नानं नाम गुरुकुलान्निवृत्तिः, सः गुरुकुलान्निवृत्तः स्यात्, गोदोहनादिव्रतं तेन कृतं स्यात् इत्येवं नियमाः न सन्ति। व्रती वा औरती वा यदि सः विरक्तः तर्हि सः ज्ञानमार्गे गन्तुं शक्नोति। अत्र व्रतादिषु अनादरः इति न मन्तव्यं, तत्र ज्ञानस्य स्तुतिः। अयम् आश्रमः अर्थात् परिव्राजकानाम् आश्रमः यत्याश्रमः एवंविधः श्रेष्ठः वर्तते येन अग्रे ब्रह्मभूयाय कल्पते इति तत्र सन्यासराश्रमार्थम् अपेक्षितं वैराग्यमुक्तं। किमर्था वयम् अन्वेष्यामहे, किमर्था वयं यक्ष्यामहे इति अपरं वचनम्। एवं विरक्तानाम् अयम् उद्गारः, किमर्थम् अध्ययनं कर्तव्यम्? अध्ययनं हि अर्थज्ञानाय, अर्थज्ञानं सम्पाद्य कर्म कर्तव्यं, कर्मकरणेन कर्मफलं लभ्यते। वयं तु विरक्ताः स्मः, कर्मफले अविरक्ताः वयं, किमर्थं कर्मानुष्ठानहेतुभूत ज्ञानहेतुभूत अध्ययनं कुर्मः? एवं किमर्था वयं यक्ष्यामहे, यागादिकं कर्म तदपि किमर्थं कुर्मः? यतः कर्मफले वयं विरक्ताः। अनन्तरं किं प्रजया करिष्यामः, येषां नोऽयम् आत्मायं लोकः इति पूर्णं वचनं। वयं प्रजया किं करिष्यामः? प्रजया मनुष्यलोकः जय्यः, एवं कर्मणाप्तलोकः, विद्यया देवलोकः इति श्रुतिर्वर्तते। अस्माकं दृष्ट्या तु पितृलोकः, देवलोकः, एवम् अन्यः अयं लोकः इति लोकविभागः, त्रयः लोकाः, अयं लोकः, पितृलोकः, देवलोकः। अस्माकं दृष्ट्या, अस्माकं नाम विरक्तानां ज्ञानिनां दृष्ट्या, इमे त्रयः लोकाः आत्मभिन्नाः न सन्ति, एक एव लोकः वर्तते अस्माकं। कः सः लोकः? आत्मैव लोकः, लोक्यते इति लोकः। अतः लोकान्तरसाधनभूतं किमपि कर्म वयं न कुर्मः। याज्ञवल्क्यः प्रव्रज, सन्यासाश्रमः श्रौतः, तत्र श्रुतिष्वर्ते याज्ञवल्क्यः प्रव्रज प्रवृज्यां स्वीकृत्य गतवान् इति सन्यासाश्रमस्य श्रौतत्वं ज्ञायते। ये प्रजामीषिरे ते श्मशानानि भेजिरे, ये प्रजान्नेषिरे ते मृतत्वं हि भेजिरे इत्यादि श्रुतिस्मृत्यविरोधात्। ये प्रजाम् ईशिरे, ये प्रजाम् इच्छन्ति, अर्थात् पुत्रो मे स्यात् इति पुत्रार्थिना सता अथवा अन्यत् कर्मफलं, तस्मिन् कर्मफले इच्छुर्भूत्वा यद्यत् कर्म करोति तेन अग्रे किं वा लभ्यते? अनित्यं फलं तु लभ्येत, किन्तु तत्फलम् अनन्तरं नश्यति इति कारणेन ये प्रजामीशिरे ते श्मशानानि भेजिरे, अन्ते को गन्तव्यं तैः? श्मशानं गन्तव्यम्। उत जातस्य हि ध्रुवो मृत्युः, ध्रुवं जन्म मृतस्य च, पुनः इमं लोकं प्रति आगच्छन्ति। तर्हि अमृतत्वं तु प्रजादिकामैः, प्रजया वा न कर्मणा न प्रजया इत्युच्यते अन्यत्र, कर्मणा वा प्रजया वा धनेन वा केनापि अमृतत्वं न लभ्यते। अमृतत्वं तर्हि कथं लभ्यते? ये प्रजां नेषिरे ते मृतत्वं विभेचिरे, ये प्रजां न इच्छन्ति। प्रजाः अपेक्षिताः इति प्रजोत्पादनार्थं गार्हस्थ्यं धर्मं ये न स्वीकुर्वन्ति, सर्वमपि परित्यज्य परिव्राजकाः भूत्वा गच्छन्ति, ते तु अग्रे ज्ञानमार्गे गत्वा ज्ञानं सम्पाद्य अमृताः भवन्ति इति अनेन वचनेन इदमवगम्यते यत् ज्ञानप्राप्त्यर्थं तत्र अर्हः यः आश्रमः सन्यासाश्रमः सः स्वीकर्तव्यः, तैः कर्मत्यागः कृतः इत्ययं न दोषः इत्यादि श्रुतिस्मृत्यविरोधात्। एतत् श्रुतिस्मृत्यनुरोधः, एवञ्च द्विविधवचनानि सन्ति,
अवश्यं कर्म कर्तव्यमिति क्वचित् कर्म त्यक्तव्यमिति अपरत्र अनयोः द्विविधयोः वचनयोः एवम् अविरोधः सम्पादनीयः अविरक्तेन सता पुरुषेण तत्तत् फलार्थं तत्तत् कर्म कर्तव्यं विरक्तेन पुरुषेण तु सर्वं कर्म त्यक्त्वा केवलं अमृतत्व साधनीभूत ज्ञानं सम्पादनीयम् अतः उभयोरपि श्रुत्योः अविरोधः सम्पद्यते ततः परं तस्मात् न धर्मानुष्ठानं ब्रह्मजिज्ञासा हेतुः एवञ्च ब्रह्मज्ञानाय वेदान्तविचारः कर्तव्यः कदा कर्तव्यः इत्युक्तौ धर्मजिज्ञासानन्तरमिति न धर्मानुष्ठानानन्तरम् इत्यपि न येन विना ब्रह्मजिज्ञासा कर्तुं न शक्यते यस्मिन् सति अवश्यं ब्रह्मजिज्ञासा जायते यस्य अभावे नैव जायते तत्तस्य हेतुः तर्हि ब्रह्मजिज्ञासां प्रति कः हेतुः केवलं साधनचतुष्टये सम्पत्तिः अतः सूत्रे अथातो ब्रह्मजिज्ञासा इति सूत्रे अथ शब्देन यः अर्थः उक्तः आनन्तर्यमिति तदनुसारं ब्रह्मजिज्ञासा अथवा वेदान्तविचारः साधनचतुष्टयसम्पन्नेन अधिकारिणा कर्तव्यः अतः ब्रह्मजिज्ञासा जायमाना यस्मिन् सत्येव नियमेन जायते यस्मिन् असति नैव जायते यस्मिन् सति यस्मिन् हेतौ सति अवश्यं ब्रह्मजिज्ञासा जायते यस्य अभावे नैव जायते तदेव तस्याः साधनं तदेव तस्याः ब्रह्मजिज्ञासायाः साधनं यशितव्यम् तच्च वक्ष्यमाणं साधनचतुष्टयमेव इति तर्हि किं तत् यस्मिन् सति अवश्यं भवति इत्यादिना यदुक्तं किं तत् यच्छब्देन उच्यते इत्युक्तौ अग्रे वक्ष्यमाणं साधनचतुष्टयं नित्यानित्यवस्तुविवेकादिकम् कस्मात् पुनः साधनसम्पन्नस्तत्र सा साधनसम्पत्तिः कथं भवति किं सर्वेषां भवति अथवा कस्यापि न भवति कस्यचित् भवति चेत् कथं भवति इत्युक्तौ तत्र साधनचतुष्टयसम्पत्तौ अपि हेतुभूतं सर्वं क्रमेण निगदति नितान्तनिर्मलस्वान्तः नितान्तम् अत्यन्तं निर्मलं शुद्धं स्वान्तम् अन्तःकरणं यस्य सः नितान्तनिर्मलस्वान्तः इति बहूनि समासः साधनचतुष्टये सम्पन्नः इत्यस्य इदं विशेषणं कुतः स्वान्तस्य नैर्मल्यं प्रतिबन्धकरागादिवासनानिवृत्त्या इत्याह निर्गत इति स्वान्तस्य नैर्मल्यं कथं जायते अन्तःकरणस्य शुद्धिः कथं जायते इत्युक्तौ रागादिदोषाः अन्तःकरणं मलिनं कुर्वन्ति रागादीनाम् अभावे अन्तःकरणं निर्मलं भवति अतः रागादिवासनया रागः न जायेत किन्तु कालान्तरे जायेत यतः संस्काररूपेण अन्तःकरणे रागादयः वर्तन्ते सवासनाः रागाः रागादिसहिताः वासनाः यदा निवर्तन्ते तदा शुद्धम् अन्तःकरणम् अतः रागादिवासनारूपकल्मषनिवृत्तिरपि कुतः तत्राः नित्य इति इदानीं प्रश्नः तर्हि रागादीनां निवृत्तिः कथं रागादीनां निवृत्तौ कः उपायः इत्येतत् क्रमेण वदति नित्य इति तत्र त्रिविधं कर्म भवति नित्यं नैमित्तिकं काम्यञ्चेति तेषां विवरणं स्वयं ग्रन्थकारः करिष्यति काम्यकर्मभिः काम्यकर्माभिरतस्य अनुष्ठीयमानमपि नित्यादि न साक्षात् कल्मषनिवृत्तिहेतुः कामवासनया शुद्धिप्रतिबन्धसम्भवात् तथा निषिद्ध अवर्जने पापेन प्रतिबन्धादित्यभिप्रेत्य नित्यानुष्ठानं विषिनष्टि काम्यनिषिद्धवर्जनपुरःसरम् इति काम्यनिषिद्धवर्जनपुरःसरं तत्र विहितं कर्म त्रिविधं भवति नित्यं नैमित्तिकं काम्यञ्चेति निषिद्धम् एव न कर्तव्यम् इति निषिद्धं कर्म अन्यत् तर्हि मोक्षार्थी किं कुर्यात् एतेषु चतुर्विधेषु कर्मसु मोक्षार्थी किं कुर्यात् कस्मिन् कर्मणि प्रवर्तेत कस्मिन् न प्रवर्तेत इत्युक्तौ निषिद्धकर्मसु नैव प्रवर्तेत तथैव काम्यकर्मस्वपि न प्रवर्तेत किन्तु नित्यं नैमित्तिकं यत् यत् उभयविधम् इदं कर्म कुर्यात्
तस्य वर्णन करोति काम्यकर्माभिरतस्य अनुष्ठीयमानमपि नित्यादि न साक्षात् कल्मषनिवृत्ति हेतु कामवासनया शुद्धि प्रतिबंध संभवात् काम्यं कर्म तत्तत् कामनया तत्तत् फलप्राप्त्यर्थं यत् कर्म क्रियते तेन सह यदि नित्यं कर्म क्रियते तर्हि कामवासनया शुद्धमिदं अन्तःकरणं मलिनं भवति अतः नित्यकर्मभिः या चित्तशुद्धिः जायेत सा चित्तशुद्धिरपि न जायेत कुतः कामादिवासनया अन्तःकरणस्य दूषितत्वात् तस्मात् तत्त्यक्तव्यम् कामवासनया शुद्धिप्रतिबन्धसम्भवात् कामवासना अन्तःकरणशुद्धौ प्रतिबन्धं कुर्यात् अतः काम्यं कर्म त्यक्तव्यं तथा निषिद्ध अवर्जने पापेन प्रतिबन्धात् यदि निषिद्धं कर्म करोति निषिद्धकर्माचरणं न त्यजति तर्हि निषिद्धकर्माचरणमपि अन्तःकरणशुद्धेः प्रतिबन्धं कुर्यात् अत एव ज्ञानमुत्पद्यते पुंसां क्षयात् पापस्य कर्मणः एवञ्च प्रतिबन्धः भवेत् निषिद्धकर्मानुष्ठानेन तस्मात् तदपि त्यक्तव्यं तर्हि किं कर्तव्यं काम्यनिषिद्धवर्जनपुरस्सरम् एतदुभयं वर्जयित्वा एवं नित्याद्यनुष्ठानस्य शुद्धेः शुद्धेश्च ऐकविभक्तिकत्वनियमं व्यावर्तयति अस्मिन् जन्मनि जन्मान्तरे वा इति मूले वर्तते अस्मिन् जन्मनि जन्मान्तरे वा अर्थात् काम्यनिषिद्धवर्जनपुरस्सरं नित्यं कर्म कृतं नैमित्तिकञ्च कृतं मोक्षार्थी सन् सः यत् कुर्यात् तत् कुर्वन् वर्तते तर्हि अस्मिन् जन्मनि तस्य फलं प्राप्नोति न वा इति एकः प्रश्नः तदा उच्यते यः साधकः अथवा मुमुक्षुर्वर्तते सः साधनानुष्ठानं तु कुर्यात् तावता अस्मिन्नेव जन्मनि तेन फलं लभ्यते इति न नियमः तर्हि फलं न लभ्यते वा सर्वं व्यर्थं वा अनुष्ठितमिति चेत् तदपि न अस्मिन्नेव जन्मनि लभ्यते इति नियमो नास्ति जन्मान्तरे अथवा ततोपि अग्रिमे जन्मनि एवञ्च नियमो नास्ति अत एव भगवानः अनेकजन्मसंसिद्धः व्यर्थं तु न भवति मुमुक्षुणा सता पुरुषेण यद्यत् कृतम् अन्तःकरणशुद्ध्यर्थं ज्ञानप्राप्त्यर्थं वा तद्व्यर्थं न भवति किन्तु ऐकभविकत्वनियमो नास्ति अस्मिन्नेव जन्मनि भवति इति नियमो नास्ति इदं तु सर्वैः अङ्गीकर्तव्यम् यतः सुकृतं वा दुष्कृतं वा तद् अवश्यं तस्य फलं तेन कर्त्रा अनुभवितव्यमेव इदानीं नैयायिकाः अपि किं वदन्ति यद्यपि समाप्त्यर्थं मङ्गलम् आचरणीयं केनचित् मङ्गलाचरणं न कृतं तथापि तत्र ग्रन्थपरिसमाप्तिर्दृश्यते इत्युक्तौ तत्र परिहारं ते कथं वदन्ति इत्युक्तौ जन्मान्तर अनुष्ठितं मङ्गलाचरणं जन्मान्तरे तेन मङ्गलम् आचरितं तेन अस्मिन् जन्मनि मङ्गलाचरणस्य अभावेपि समाप्तिर्दृश्यते तावता कार्यकारणभावः न हीयते समाप्तिः कार्यं मङ्गलं कारणं तद्वदिहापि इदं सर्वत्र आस्तिकदर्शनेषु समानं तद्वत् मुमुक्षुणापि यद्यदनुष्ठितं तत् ऐकभविकत्वनियमं व्यावर्तयेत् अस्मिन्नेव जन्मनि भवेत् इति नियमो नास्ति इति दर्शयितुम् अस्मिन् जन्मनि जन्मान्तरे वा इति अनेकजन्मसंसिद्धः ततो याति पराङ्गतिं न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति अर्जुनम् उद्दिश्य वदति तात इति सम्बोध्य अर्जुनं पुत्रवत् पुत्रवत् शिष्यम् उपदिश्य उपदिशन् वदति भगवान् कल्याणकृत् दुर्गतिं कदापि न गच्छति कल्याणकृत् यः शुभं कर्म अनुतिष्ठति सः दुर्गतिं नैव गच्छति इत्यादि स्मृतेः जन्मान्तर अनुष्ठितस्यापि जन्मान्तरोपकारकत्वसम्भवादिति भावः अतः अस्मिन् जन्मनि जन्मान्तरे वा काम्यनिषिद्धवर्जनपुरस्सरं यदनुष्ठितं कर्म तेन कर्मणा यः नितान्तनिर्मरस्वान्तः साधनचतुष्टये सम्पन्नः सः अधिकारी एवं काम्यनिषिद्धवर्जनपुरस्सरं इह जन्मनि जन्मान्तरे वा अनुष्ठितनित्यादिक्षपितकल्मषस्य बहुरीसमासः तत्र क्षपितकल्मषः क्षपितानि कल्मषानि यस्य पुरुषस्य सः पुरुषः तस्य विवेकादिसाधनचतुष्टयसम्पत्तौ कारणमाह आपाततः इति अग्रे वक्ष्यमाणरीत्या नित्यानित्यवस्तुविवेकादिकम् अस्य अधिकारिणः विशेषणं भवति अत उच्यते
विवेकादि साधन चतुष्टय संपत्तो कारणमाह आपाततः इति। आपाततः वेदार्थम आपाततः जानाति सर्वात्मना न जानाति। अत्र आपाततः वेदांत वाक्यार्थ ज्ञानम कीदृशमिति वदति। आपाततः विचारेण इदमित्थमेव इति पर्यवधारणम अंतरेण अधिगत अखिल वेदार्थ। आपाततः अधिगत अखिल वेदार्थ। अखिल वेदार्थ अनेन अधिगतः किंतु आपाततः अधिगतः। विचारे कृते सति अस्य अर्थः अयमेव इति निश्चयो जायते। यदि विचारः न कृतः केवलं व्याकरणाद्यङ्गेन अस्य अङ्गानां अध्ययनेन अस्य वाक्यस्य अयमर्थो भवितुम् अर्हति इति तत्रापि काचित् मतिः किञ्चित् ज्ञानं जायते। तद्यद्यपि दृढं न भवति तथापि विचारं प्रति कारणं भवति अस्य वाक्यस्य अयमर्थो भवितुमर्हति इति विचारं विनापि किञ्चित् ज्ञानं सम्पाद्य यः आपाततः अधिगतः अखिल वेदार्थः पुरुषः वेदशब्दः वेदान्तविषयः। आपाततः अधिगतः अखिल वेदार्थः नाम वेदान्तार्थः वेदान्तानाम् उपनिषदाम् अर्थः तेन आपाततः ज्ञातः स्यात्। वेदार्थज्ञाने हेतुमाह विधिवदिति विधिवदधीत विधिम् अर्हति। तत्र स्वयं वदति व्याख्याकारः ब्राह्मणेन षडङ्गो वेदो निष्कारणो अध्येतव्यो ज्ञेयश्च इति श्रुतिवचना श्रुतिरेव वदति। तत्र षडङ्गानि व्याकरणादि अङ्गानि व्याकरणाद्यङ्गसहितः वेदः अध्येतव्यः इति वचनात् नित्याध्ययन विद्युपस्थापित वेदान्तवचोभिः निरुक्त व्याकरणाद्यङ्गोपकरणैः अनवबुद्ध तात्पर्यलिङ्गैः अधिगत अखिल वेदान्तार्थः इत्यर्थः। मूले उक्तम् अर्थं विशदयन्ति। कः अधिकारी वर्तते प्रकृते इत्युक्तौ तेन विधिवत् व्याकरणाद्यङ्गसाहित्येन वेदः अधीतः। वेदः अधीतः तेन सह आपाततः वेदार्थोऽपि ज्ञायते किन्तु इदम् इत्थमेव इति निश्चयो नास्ति। वेदान्तार्थः अयमेव इति निश्चयो न जायते किन्तु अयम् अर्थः भवितुम् अर्हति प्रायः एवमेव स्यात् इति सम्भावना तु तस्य जायते निश्चयो नास्ति। अयम् अधिकारः सर्वस्मिन्नपि शास्त्रे अग्रे शास्त्रप्रतिपाद्यः अर्थः येन न ज्ञायते किन्तु किञ्चित् अन्यत् ज्ञायते स अधिकारी इत्युच्यते। यथा तत्र बालानाम् इति तर्कसङ्ग्रहस्य मङ्गलश्लोके बालानां सुखभूताय इत्युक्तौ के ते बालाः भवन्ति इति चेत् तत्र स्तनन्दयः शिशुः बालः इति अभिप्रायो न किन्तु अधीतव्याकरणकोशादिमान् अनधीतन्यायशास्त्रः। तद्वदिहापि अखिलवेदार्थः अनेन आपाततः ज्ञायते वेदान्तार्थोऽपि आपाततः ज्ञायते किन्तु निश्चयात्मकं ज्ञानं नास्ति। अतः अयम् इदानीं ब्रह्मजिज्ञासां कर्तुम् अधिकृतः भवति। नित्याध्ययन विद्युपस्थापित वेदान्तवचोभिः निरुक्त व्याकरणादि अङ्गोपकरणैः अनवबुद्ध तात्पर्यलिङ्गैः अधिगत अखिलवेदान्तार्थः। तात्पर्यलिङ्गपूर्वकं वेदान्तार्थः तेन न ज्ञातः। एतदुक्तं भवति वस्तुतः नाम मूले मूलकारेण यदुक्तं तस्य अर्थं स्ववाक्यैः इति व्याख्यानकारः विशदयन्ति। वस्तुतः चित्सदानन्दब्रह्मस्वभावोऽपि आत्मा अयमात्मा जीवः वस्तुतः अखण्डसच्चिदानन्दरूपः तथापि अनाद्यनिर्वाच्य अविद्यासम्बन्धलब्धजीवभावः अयमात्मा सच्चिदानन्दरूपोऽपि सन् जीवः जातः। कथं जीवः जातः? अनादि अनिर्वचनीय अविद्यासम्बन्धात्। अविद्यायाः स्वरूपं स्वयं ग्रन्थकारः अग्रे वक्ष्यति अविद्या अनादिः अनिर्वचनीया इत्येवं। तया अविद्यया सम्बद्धः सन् अयम् आत्मा जीवो जातः लब्धजीवभावः अविद्याकामकर्मवशङ्गतः। अविद्यावशकः तस्मादेव कामः जायते तस्मादेव कर्माणि करोति। अतः अविद्याकामकर्मवशङ्गतः काम्यनिषिद्धादि अनवरतम् आचरन्
एवञ्च अविद्यासम्बन्धादेव स्वस्वरूपम् अज्ञात्वा यत्किञ्चित् सुखलेशं प्राप्तुं शास्त्रीयं वा अशास्त्रीयं वा यत्किञ्चित् कर्म करोति तत्र काम्यमपि करोति निषिद्धमपि करोति तथा आचरन् तत् फलभूतस्वर्ग नरकौ भुञ्जानः यदि कर्म कृतं तर्हि फलम् अवश्यम् अनुभवितव्यं सः स्वर्गो वा स्यात् नरको वा स्यात् अतः स्वर्गनरकौ भुञ्जानः तद्भोगवासनावासितस्तदनुरूपं पुनः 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 कर्म पुनः फलम् इत्येवम् एकवारं कर्म कृत्वा तस्य फलं लब्ध्वा यदि तत् फलम् इष्टम् आत्मनः अनुकूलम् इति मन्यते तर्हि पुनः तद्वासनया पुनः कर्म करोति पुनः कर्म कृत्वा पुनः कर्मफलं लभते तद्वासनया वासितः सन् पुनः तत्फलप्राप्त्यर्थं तदेव कर्म करोति अर्थात् तत्सजातीयमन्यत् कर्म एवं फलं प्राप्तुम् इच्छया निरन्तरं कर्म करोति फलञ्च भुङ्क्ते इत्येवम् अयं संसरन् घटीयन्त्रवत् कुलालचक्रवद्वा ऊर्ध्व अधस्थिर्यभ्रमणम् अविश्रमम् अनुभवन् एवं कर्म कुर्वन् कर्मफलञ्च भुञ्जानः घटीयन्त्रवत् तत्र समयस्य निर्धारणार्थं यन्त्रं यथा अस्मिन्नपि काले घटीयन्त्रं पूर्वं तु जलम् आश्रित्य समयस्य निर्धारणं क्रियते स्म तत्र घटीयन्त्रे शलाकाः पुनः पुनः ऊर्ध्वं गच्छन्ति पुनः अधः आगच्छन्ति तद्वदयमपि जीवः ऊर्ध्वं गच्छति पुनः इमं लोकम् आगच्छति अथवा कुलालचक्रवत् कुलालचक्रमपि तथैव घटीयन्त्रं तु ऊर्ध्वम् अधश्च भ्रमति कुलालचक्रं तिर्यग्रूपेण भ्रमति जीवस्य भ्रमणं कथं भवति इत्युक्तौ कथमपि भवति तस्य कर्मानुसारं स्व ऊर्ध्वं गच्छेत् अथवा अधः गच्छेत् अथवा यस्मिन् यस्यां भूमौ तेन कर्म कृतौ तत्रैव अन्यत् जन्म प्राप्नुयात् तत्र स्थाणुमन्येन संयन्ति यथा कर्म यथा श्रुतं स्वकर्मानुसारं यत्किञ्चित् फलं प्राप्नोति अनवरतम् एवम् अनुभवन् हृष्टः कृतार्थः मूढोः दुःखी वा कदाचिदात्मानं सः हृष्टः इति मन्यते अहं कृतार्थः सर्वं मया कृतम् इति मन्यते कदाचित् मूढः इति मन्यते कदाचित् दुःखी कदाचित् सुखी इत्येवम् आत्मानं मृषैव मन्यते केवलं मन्यते अर्थात् नायं वस्तुगत्या हृष्टः न वा दुःखी न वा मूढः किन्तु अविद्यासम्बन्धात् एवंविधं कर्म कुर्वन् आत्मानं हृष्टः मूढः इत्येव मन्यते स पुनः एकः काम्यो परो नित्यस्तथा नैमित्तिकः परः प्राधान्येन फलं शुद्धिः आर्थिकी काम्यकर्मणः प्राधान्येन मनःशुद्धिः नित्यस्य फलमार्थिकं केवलं प्रत्यवायस्य निवृत्तिः पितरस्य तु इत्यादि पुराणवचनात् अतीत अनेकजन्म सुकृत यादृच्छिक पुण्यपुञ्ज परिपाकोदयवशात् काम्यफलेषु जातदोषबुद्धिः आध्यात्मिकादिदुःखत्रयञ्च निषिद्धाचरणफलम् आकलयन् एवम् उच्यते अत्र निरन्तरं संसरन् अयं जीवः कर्म कुर्वन्नेव वर्तते कर्म च कथं फलं ददाति इति सूतसंहितावचनं तत्र उदाह्रियते एकः काम्यः अपरः नित्यः तथा नैमित्तिकः परः प्राधान्येन फलं शुद्धिः आर्थिकी काम्यकर्मणः काम्यकर्मणः फलं तु तत्तत् फलमेव प्रधानं शुद्धिः आर्थिकी आर्थिकशुद्धिः इत्युक्तौ अत्र चित्तशुद्ध्यर्थमेव तानि कर्माणि न विहितानि किन्तु तत्तत् फलमेव प्राधान्येन इच्छन्ति इति कारणेन फलं प्रधानं तेषाम् अनन्तरं नित्यकर्मणः कथमित्युक्तौ नित्यकर्मणां तु फलं नास्ति चित्तशुद्धिरेव मुख्यं फलं प्राधान्येन मनःशुद्धिः नित्यस्य फलम् आर्थिकं नित्यकर्माणामपि फलं वर्तते ब्रह्मलोकावाप्तिर्भवति इत्यस्मिन्नर्थे पुराणवचनानि सन्ति अतः तत्तु फलम् आर्थिकं मुख्यं फलं तु भवति मनःशुद्धिः केवलं प्रत्यवायस्य निवृत्तिः इतरस्य तु नैमित्तिकं कर्म यद्वर्तते तस्य तु किं फलमित्युक्तौ प्रत्यवायपरिहारः प्रत्यवायपरिहारार्थं तत् कर्म कर्तव्यं निमित्ते सति तत्र स्वयं उदाहरणं दर्शयति ग्रन्थकारः नैमित्तिकं कर्म कथं भवति इति तत् तत्रैव पश्यामः इत्यादि पुराणवचनात् अनेकजन्मसुकृतयादृच्छिकपुण्यपुञ्जपरिपाक
परिपाकोदे वशात् संसारतः जीवस्य कदाचित् पूर्वकृत पुण्य पूर्वकृत पुण्याकर्मणां परिपाकवशात् ब्रह्म जिज्ञासा जायते अर्थात् निरंतरं दुःखं अनुभूय अनुभूय अस्मात् कर्मणः कर्मफलभूता दुःखाद्वा कथं वा मम मुक्तिः अहं तु नित्यं शाश्वतं यत् अमृतत्वरूपं फलं तदेव प्राप्तुम् इच्छामि अस्मात् अनित्यसुखात् दुःखाद्वा कथं वा अहं मुमुक्तो भवेयम् इति कदाचित् पुण्यपरिपाकवशात् कस्यचित् मुमुक्षोरेव मनुष्याणां सहस्रेषु कश्चित् यतत् सिद्धये इत्युक्तरीत्या कस्यचिदेव एवं रीत्या ब्रह्म जिज्ञासा उत्पद्यते सः काम्यफलेषु जातदोषबुद्धिः सः किं करोति इत्युक्तौ काम्यफलेषु जातदोषबुद्धिः काम्यकर्मफलेषु दोषं पश्यति कुतः काम्यफलं तु अनित्यं भवति इति कृत्वा नास्ति कृतः कृतेन कृतेन कर्मणा मोक्षः न लभ्यते इति कृत्वा विरक्तः सन् आध्यात्मिकादि दुःखत्रयञ्च निषिद्धाचरणफलम् आकलयन् काम्यफलेषु जातदोषबुद्धिः आध्यात्मिकादि दुःखत्रयञ्च निषिद्धाचरणफलम् आकलयन् आध्यात्मिकादि दुःखत्रयं तत्र आध्यात्मिकम् आदिभौतिकम् आदिदैविकं चेति त्रिविधं दुःखं तदपि दुःखं निषिद्धाचरणफलम् आकलयन् निषिद्धकर्माचरणेन प्राप्तं फलम् इदम् इति मन्वानः काम्यनिषिद्धे परित्यज्य एवञ्च निषिद्धकर्मणापि फलं तेन नेष्यते दुःखं काम्यकर्मणः अपि फलं नेष्यते कुतः अनित्यम् अतः तदुभयं त्यक्त्वा काम्यनिषिद्धे परित्यज्य त्यजन् ईश्वरार्पणबुद्ध्या अनुष्ठितनित्यादिक्षपितकल्मषतजा किन्तु ईश्वरार्पणबुद्ध्या नित्यं नैमित्तिकञ्च कर्म करोति कुतः तत्तु तस्य कर्तव्यं श्रुत्या तस्य कर्तव्यतया यत् कर्म विहितं तत् फलेच्छया न करोति किन्तु ईश्वरार्पणबुद्ध्या करोति तथा कुर्वन् क्षपितकल्मषतया तस्य अन्तःकरणं निर्मलं भवति तेन नितान्तनिर्मलस्वान्तः अधीतसाङ्गवेदार्थ आपातालोचनया लब्धविवेकादिसाधनसम्पन्नः यस्मात् सः नितान्तनिर्मलस्वान्तः अधीतसाङ्गवेदार्थ आपात आलोचनया वेदार्थः कः वेदान्तार्थः कः इति तेन न ज्ञायते इति न आपाततः तेन ज्ञायते एव अतः लब्धविवेकादिसाधनसम्पन्नः तेन विवेकादिकम् अग्रे वक्ष्यमाणं यत् नित्यानित्यवस्तुविवेकादिकं तत् आपाततः ज्ञानेनैव तस्य सम्पन्नम् अतः स्वात्मयाथात्म्यजिज्ञासु स्वस्य स्वरूपं किम् इति ज्ञातुमिच्छन् वेदान्ताधिकारी अयं वेदान्ते अधिक्रियते यस्य नित्यानित्यवस्तुविवेकादिसाधनं लब्धं कुतः लब्धम् आपाततः वेदार्थः तेन ज्ञातः किन्तु वेदान्तार्थनिश्चयो न जातः तस्मात् सः अस्मिन् वेदान्तविचारे ब्रह्मजिज्ञासायां प्रवर्तते इति अस्य वाक्यस्य अर्थः तदा काम्यनिषिद्धवर्जनपुरस्सरम् इत्युक्तौ किं काम्यं कर्म किं नित्यं किं नैमित्तिकम् इति विशेषाकाङ्क्षायां क्रमेण सर्वं ग्रन्थकारः विवृणोति अस्तु अद्य अत्रैव समापयामः मङ्गलश्लोकं वदामः अखण्डं सच्चिदानन्दम् अवाङ्मनसगोचरम् आत्मानमखिलाधारम् आश्रये भीष्टसिद्धये।